सहस्रात्मानं विश्वतोमुखम् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो विद्त्वा अत्यतिष्ठद्दशाङ्गुलम् जगज्जलपालं चलत्तण्डुकालं शरच्चन्द्रभालं महादैत्यकालं नभोनीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहं भुजे विष्णुचक्रं गदाशक्तिशूलम् भजच्छङ्खपद्मं करेर्णव्यरत्नम् स्फुरद्वैकुण्ठरूपं दयानिधिसारम् सुपद्मासहारं भजेऽहं भजेऽहं शरच्चन्द्रबिम्बाननं चारुशोभं लसत्कुण्डलाङ्गं जगज्जीवनाङ्गम् समस्ताभिरामं प्रियलक्ष्मीगृहं सदा बद्धहस्तं भजेऽहं भजेऽहं जगत्कारणं कारणज्ञानरूपम् सुराधीशदिश्यं त्रिभङ्गं मनोजम् नरहरे समुद्भूतविशालविशालम् सदा देवभक्तं भजेऽहं भजेऽहं समस्तार्तिनाशं सुदुःखनिवृत्तिं सुपुण्यप्रदां दैत्यसंहर्तृचित्राम्